व्याख्या मुद्रां करसरसियै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिगृध्रे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीश। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि तत्र जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति पटलस्य संस्थापकः डॉक्टर राजकुमारः। समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। इको गुणवृद्धि इति सूत्रस्य व्याख्यानं सम्पन्नम्। अद्य न धातुलोप आर्धधातुके इति सूत्रस्य व्याख्यानं सम्पद्यते। तत्र न धातुलोप आर्धधातुके इति सूत्रे इको गुणवृद्धि इति सम्पूर्णं सूत्रम् अनुवर्तते। धातु लोप इत्यस्य तत्र आवर्थः भवति। अत्र धातुलोपः इत्यत्र धातु इति कर्म उपपदे लुप धातोः अत्र अणप्रत्ययः धातुं लोपायति इति धातुलोपः। तस्य अर्थः भवति धातुलोपनिमित्तके आर्धातुके परे। इको गुणवृद्धि नस्तः इति सूत्रार्थः एतस्य निष्पद्यते। एतस्य तत्र उदाहरणं सिद्धान्तकौमुद्यादिषु उक्तं वर्तते। लोलुवः। अत्र लोलुवः इत्यत्र आर्धातुकलोपनिमित्तकं यद्वर्तते तस्मिन् परे अत्र लु घटकस्य उकारस्य अत्र न भवति। यतोहि अत्र तत्र लुङि धातोः यगन्तात् पचाद्यचि सति यङ्गोचि च इति अच प्रत्ययम् आसाय आदाय तत्र यङ्गालुक् इत्यत्र लुक् भवति। तत्र अच प्रत्ययस्य तत्र आर्धातुक संज्ञा भवति। यतोहि अच प्रत्ययम् आदाय एव यङ्गोचि च इति सूत्रेण तत्र यङ्गः लुक् भवति इति कृत्वा अत्र यङ् लोक निमित्तकं वर्तते अच प्रत्ययः। अत्र यङ् धात्वंशः भवति। तो धात्वंश लोप निमित्तके आर्धातुके अच प्रत्यय परे अत्र प्राप्ता या तत्र गुणः यः प्राप्तः भवति तस्य अत्र लोपः तत्र तस्य अत्र अनेन सूत्रेण निषेधः भवति इति तत्र तात्पर्यम् एवं रूपेण सिद्धान्तकौमुद्यादिषु तत्र व्याख्यातं वर्तते। अत्र भाष्यकारः एतस्य सूत्रस्य प्रत्येकं पदं व्याख्याति। तस्मिन् विषये विचारः वर्तते। अत्र एतस्य सूत्रस्य पदकृत्यं पूर्वं विदधाति भाष्यकारः। तत्र प्रथमः प्रश्नः भवति धातुग्रहणं किमर्थं? न धातुलोप आर्धातुक इति सूत्रे धातुग्रहणस्य का आवश्यकता वर्तते? तत्र सामान्येन विचारः भवति यद् धातुग्रहणं विनापि तत्र लोप विशेषणार्थं यत् आर्धातुकं तत्र ग्रहणं वर्तते तत्र ये अनुबन्धाः भवन्ति अनुबन्धानां लोपः अनिमित्तिकः। तत्र तस्य निमित्तं केवलम् उपदेशः भवति। उपदेशे अन्ते मलि स्यात्। तो अत्र
तदर्थम् अत्र गुणनिषेधस्य आवश्यकता न वर्तते, अत एव अत्र धातुग्रहणस्य आवश्यकता नास्ति। तदेव भाष्यकारः समाधानं वदति, इह मा भूत् लूय लविता लवितुं पविता पवितुं, लूय छेदने पुञ् पवने इति धातु। अत्र यकारः अनुबन्धः, तस्य लोपः भवति। अत्र धातुग्रहणं न क्रियते चेत् तर्हि अत्र यः यकारस्य लोपः भवति, संज्ञायां जातायां लोपः यत् भवति, तेन अत्रापि लोपः वर्तते। अतः आर्धातुके परे अत्रापि गुणनिषेधः अनेन सूत्रेण स्यात्। लूय धातोः यदा त्रिच् प्रत्ययः भवति अथवा तुमुन् प्रत्ययः भवति, एवं पूञ् धातुः यदा त्रिच् प्रत्ययः भवति तुमुन् प्रत्ययः भवति, तुच् प्रत्ययोऽपि आर्धातुकसंज्ञकः, तुमुन् प्रत्ययोऽपि आर्धातुकसंज्ञकः। तेन उभयत्रापि यकारस्य लोपस्य सत्वात् अत्र गुणनिषेधः प्राप्नुयात्। तेन लविता लवितुं पविता पवितुम् इत्यादि प्रयोगाणां सिद्धिः न स्यात्। यदा धातुग्रहणं क्रियते तदा काचित् हानिः नास्ति, यतोहि धातुसंज्ञा अनुबन्ध विनिर्मुक्तस्यैव भवति। अर्थात् लूय यः पठितः वर्तते धातुपाठे, एवमेव पूञ् यः धातुपाठे पठितः तस्य धातुसंज्ञा एव नास्ति। धातुसंज्ञा कस्य भवति? तत्र अनुबन्ध विनिर्मुक्तस्य। अनुबन्ध विनिर्मुक्तः तावत् अत्र लू इत्येव भवति, पू इत्येव भवति, अतः तस्यैव धातुसंज्ञा भवति। तस्मिन् समये नहि कश्चिदंशस्य लोपः वर्तते इति कृत्वा न धातुलोपार्धधातुके इति सूत्रस्य तत्र प्रवृत्तिरेव न भवति। तस्मात् हेतोः तत्र गुणनिषेधः न प्रवर्तते, यतोहि तत्र लू शब्दस्यैव क्रियावाचित्वं वर्तते। भ्वादिव धातवः यत् सूत्रं वर्तते, क्रियावाचिनो भ्वादिव धातुसंज्ञासु हि इति तस्य अर्थः। अतः क्रियावाचित्वं लूय इत्यत्र नास्ति, ऊय इत्यत्र नास्ति, अपितु अनुबन्ध विनिर्मुक्तः यः लू इति वर्तते, पू इति वर्तते, तस्यैव क्रियावाचित्वात् तस्यैव तत्र धातुसंज्ञा भवति इत्युच्यते। अतएव अत्र प्रतिपादे तथा प्रदीपकारः सः कथयति, अत्र अनुबन्धो न धात्वेकदेशः यस्मात् उपदेशे एव इति संज्ञा प्रयोगितु लू शब्द एव धातुसंज्ञा केवलम् असौ इत् कार्यं लभते। लू शब्दस्य भी क्रियावाचित्वम् इत्यस्य युक्ता धातुसंज्ञा। तस्मिन् समये धातुसंज्ञा न भवति, एतस्य कारणं दत्तम्। उपदेशे विद्यमानः यः लू इति स्वरूप तत्र शब्दः वर्तते, तस्य धातुसंज्ञा न भवति, क्रियावाचित्वाभावात्। यदा अनुबन्धविनियुक्तः लू इति सम्पद्यते तदैव तस्य धातुसंज्ञा भवति। एवं रूपेण प्रतिपादितवान्। अत्र शंका भवति यत् धातुपाठे लू इति पठितः वर्तते, धातुपाठे तस्यैव पाठः यत्र क्रियावाचित्वं वर्तते, अतः भवतु नाम अनुबन्धविनियुक्तस्यैव संज्ञा, यतोहि तत्र सूत्राणां तथा प्रवृत्तिः वर्तते, किन्तु लू इत्यवस्थायां तस्य क्रियावाचित्वं कथं नास्ति इत्यपि काचन शंका भवितुमर्हति। तदा उच्यते तत्र गणपाठे येषां तत्र स्वरूपं वर्तते तत्र यतोहि सूत्रं किमस्ति? गणपठितत्वे सति क्रियावाचित्वं धातुत्वं। तर्हि कार्यकारणभ्यां तत्र अनुबन्धविनिर्मुक्तं यत् स्वरूपं वर्तते धातोः तस्यैव क्रियावाचित्वं स्वीक्रियते, तत्रैव क्रियावाचित्वं प्रतीयते। अतएव
तस्यैव धातु संज्ञा भवति तथैव प्रतिपादयति नागेशभट्टोऽपि अन्वय व्यतिरेकाभ्यां तस्यैव क्रियावाचित्वावगमात् गणिपठित क्रियावाचिनां च धातुत्व विधानात् इति भावः। एवं रीत्या तत्र प्रदीपकारस्यापि समाधानं तथैव वर्तते, उद्योतकारस्यापि तथैव समाधानं वर्तते इति कृत्वा धातु संज्ञा अनुबंध विनिवृत्तस्यैव भवति क्रियावाचित्वस्य तत्र सत्वात्। अतएव अत्र धातु ग्रहणं क्रियते इत्थम् एतस्य पदकृत्यं भगवता भाष्यकारेण विहितम्। अनन्तरम् आर्धातुके इति पदस्य विषये तत्र चिन्तनं भवति यत् आर्धातुके इति किमर्थम्। तत्र आर्धातुके इत्यस्य विषये यत् चिन्तनं तस्य विषये भाष्यकारः समादधाति त्रिधा बद्धो वृषभो रोरवीति। अत्र ति इति सार्वधातुक संज्ञकः, तस्मिन् परे यगः लुक् भवति। अतः अत्रापि यद्यपि यङः लुकः सत्वात् तत्र धातुलोपः वर्तते, किन्तु स धातुलोपः आर्धातुक निमित्तकः नास्ति, अपि तु सार्वधातुक निमित्तकः वर्तते। फलतः अत्रापि गुणनिषेधः स्यात्। तेन रोरवीति इति प्रयोगः ऋग्वेदे प्रयुक्तः सिद्ध एव न स्यात्। अतः एतस्य प्रयोगस्य सिद्ध्यर्थम् एतस्मिन् सूत्रे अर्थात् न धातुलोपार्धातुके सूत्रे आर्धधातुग्रहणं कृतं वर्तते। तेन अत्र सार्वधातुकत्वस्य सत्वात् धातुलोपनिमित्तकत्वं यद्यपि ति इति प्रत्यय वर्तते, किन्तु आर्धातुकत्वं नास्ति। तस्मात् हेतोः गुणनिषेधस्य अप्रवृत्तत्वात् अत्र गुणः भवति। तेन रोरवीति इति रूपं सिद्ध्यति। अत्र अनयोः पदयोः पदकृत्यं तत्र संजातम्। अधुना भिन्नः प्रश्नः वर्तते। स च प्रश्नः भवति किं पुनः इदम् आर्धातुकग्रहणं लोपविशेषणम् आर्धातुक निमित्ते लोपे सति ये गुणवृद्धि प्राप्नुतः तेन भवतः आयुषित गुणवृद्धि विशेषणम् आर्धातुग्रहणं धातुलोपे सति आर्धातुक निमित्ते ये गुणवृद्धि प्राप्नुतः तेन भवतः। किम अत्र आर्धातुकस्य आर्धातुग्रहणस्य स्वरूपं वर्तते इति प्रश्नः। अत्र किम एतस्मिन् विषये प्रश्नः कथं जातः। अत्र अथवा तत्र उभयोः विशेषणं वर्तते इत्यपि कश्चन तत्र भवितुमर्हति। यतोहि यत्र प्रदीपकारः तथैव कथयति आर्धातुग्रहणं लोप विशेषणं वा गुणवृद्धि विशेषणं वा बहुव्रीहि पक्षे उभय विशेषणं वा इति पक्षत्रय संभवात् प्रश्नः इत्यपि तथा तत्र दर्शयति। एवं रूपेण यः अयं प्रश्नः वर्तते एतस्मिन् विषये भाष्यकारः तत्र पृच्छति किञ्चातः। अर्थात् आर्धातुग्रहणं तत्र लोपविशेषणं वा भवतु अथवा गुणवृद्धिविशेषणं वा भवतु, अनेन किं जायते। अत्र समाधानं भगवता भाष्यकारेण दीयते। यदि लोप विशेषणम् उपेद्धः प्रेद्धः अत्रापि प्राप्नोति अथ गुणवृद्धि विशेषणं क्रोपयति अत्रापि प्राप्नोति।
अत्र इन्धि धातु वर्तते, तस्मात् तक्ता प्रत्यय कृते सति इद्धः इति रूपं भवति। यदा उप इति उपसर्गः तत्र संयोज्यते, प्र इति उपसर्गः वा संयोज्यते, तदा उपेद्धः प्रेद्धः इति भवति। अत्र उक्त प्रत्ययम् आदाय, उक्त प्रत्ययः अत्र आर्धातुकसंज्ञकः, यतो हि तत्र किति परे अनिता हृदा किङिति सूत्रेण तत्र नकारस्य लोपः वर्तते इन्ध इत्यत्र। अतः आर्धातुक लोप निमित्तकत्वम् अत्र वर्तते। तेन अत्र यः गुणः प्राप्नोति आद्गुणः इति सूत्रेण उपेद्धः प्रेद्धः, तर्हि अत्रापि तस्य गुणस्य निषेधः स्यात्। अथ गुणवृद्धिविशेषणं तदा कुनोपयति इति तत्र दत्तं वर्तते। तत्र क्नु धातोः तत्र णिच् प्रत्ययः भवति, अर्त्रे ब्लीरिः इति सूत्रेण तत्र पुगागमः भवति, कुनुप इति जायते। तत्र णिचि परे गुणे सति कुनोपि इति भवति, लट् लकारे कुनोपयति इति रूपं जायते। अत्र कुनुय धातोः अत्र पुकि सति तन्निमित्ते परे अत्र लोपः ब्योलवर् इत्यनेन यकार लोपः भवति, तेन धातु लोपः संजातः। तत्र णिच् निमित्तकं निमित्तिकायात्र यद् गुणः अत्र वर्तते तस्य न धातु लोपः अर्धातुके सूत्र निषेधः स्यात्, तेन कुनोपयति इति रूपस्य सिद्धिर्न स्यात्। अतः उभयत्र दोषः, अर्थात आर्धातुक विशेषण पक्षेपि दोषः, अथ च गुणवृद्धि विशेषण पक्षेपि दोषः। तर्हि उभयत्र दोषस्य सत्वात् किं विधेयमत्र इति कश्चन प्रश्नः भवति। भाष्यकारः कथयति यथेच्छसि तथास्तु, अर्थात प्रश्नकर्तारं प्रति भाष्यकारः कथयति भवान् यदिच्छति तथा करोतु इत्यर्थः, तथैव भवति। तर्हि तत्र यस्य तत्र लोप विशेषण इति पक्षः, तस्य सः कथते अस्तु लोप विशेषण। लोप विशेषण यदा भवति तर्हि तत्र दोषः दत्तः आसीत् उपेद्धः प्रेद्धः, अत्र दोषः स्यात्। यद्यपि अत्र यः आद्गुणः इति सूत्रेण गुणः विहितः, सः गुणः तत्र इग्लक्षणः नास्ति, अतः न धातुलोपार्धातुके इति सूत्रस्य तु प्रवृत्तिरेव नास्ति। पुनः तत्र उपेद्धः प्रेद्धः इत्यत्र अयं तत्र दोषः कथं दत्तः इति एकः प्रश्नः आयाति। किन्तु अत्र यतो हि अन्यः परिहारः कश्चन भवितुमर्हति, यस्य विषये भगवान् भाष्यकारः प्रतिपादयति, अतः यः एवं भूतः परिहारः यत् परिहारः यत् अनिग्लक्षणः अयं गुणः एतस्य प्रतिषेधः न धातुलोपार्धातुके इति सूत्रेण न भवति, अयम् उपायः तत्र अनाश्रितः वर्तते। अत्र अतएव अत्र दोषस्य उद्धारं भिन्नरीत्या भाष्यकारः विदधाति। बहिरंगो गुणः अंतरंगः प्रतिषेधः, असिद्धं बहिरंगम अंतरंगे। अत्र गुणः बहिरंगः न धातुलोप अर्धातुके इति सूत्रेण विहितः यः प्रतिषेधः स अंतरंगः। कथम अंतरंगः कथम वा बहिरंगः इत्यस्मिन् विषयेपि विचारः आवश्यकः। तत्र पक्षद्वयम्, एकः पक्षः
वर्तते यत् पूर्वं धातुः उपसर्गेण युज्यते पश्चात् कार्येण इति एकः पक्षः, अपरः पक्षः पूर्वं धातुः कार्येण युज्यते पश्चात् उपसर्गेण इति द्वितीयः पक्षः। तो यतः यदा पूर्वं प्रत्ययः पश्चात् उपसर्गयोगः तदा प्रतिषेधः अन्तरङ्गः भवति, गुणः बहिरङ्गः भवति। कथं? तत्र गुणः प्र इति इद् इति सम्पूर्णं समुदायम् अपेक्षते। अतएव तत्र गुणः बहिरङ्गः भवति। प्रतिषेधः केवलं तत्र केवलं निमित्तत्वेन आर्धातुकसंज्ञकं प्रत्ययं गृह्णाति इति अंतर्भूत निमित्तकत्वम् अंतरंगत्वं बहिर्भूत निमित्तकत्वं बहिरंगम् इति कृत्वा अत्र गुणः बहिरंगः भवति, प्रतिषेधान्तरंगः भवति। किन्तु यदा पूर्वं धातु सर्गेण युज्यते पश्चात् कार्येण इति अयं पक्षः यदा वर्तते तदा गुणः अंतरंगः भवति, पश्चात् प्रत्योत्पत्तौ सत्यां निषेधः अंतरंगः भवति। सर्वथा बहिरंगस्य असिद्धत्वात् इष्य सिद्धि जायते। यद्यपि नाजानान्तर्ये इति निषेधस्य कथंचित् तत्र इति निषेधात् परिभाषा प्रवृत्तिः कदाचित् वार्यते इति वक्तुं शक्यते, किन्तु यत्र कार्यविधौ आनन्तर्येण अचोराश्रयणं तत्रैव एतस्य निषेधस्य उपस्थानात् इयं परिभाषा अत्र न प्रवर्तते इति तत्र परिभाषा विषये तथा सम्पादितं वर्तते। अतः भाष्यकरस्य यत् समाधानं वर्तते तत् पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इति पक्षमादायैव अयं दोषः वर्तते इति उच्यते। अत्र भाष्यकारः पूर्वं तत्र कथयति यद्देवं नार्थः धातुग्रहणे। यदा अत्र एवं वर्तते तर्हि धातुग्रहणस्य आवश्यकता एव नास्ति। धातुग्रहणं विनापि तत्र निषेधस्य प्रवृत्तिः स्यात्, यतोहि निषेधः अन्तरङ्गः, अन्तरङ्गत्वात् स्वयमेव तस्य निषेधः स्यात्। धातुलोपस्य तत्र धातुग्रहणस्य आवश्यकता एव नास्ति। तदा प्रश्नः भवति यद् भवता तत्र धातुग्रहण विषये लूय लविता लवितुं लवितव्यम् एवं रूपेण तत्र प्रयोगान् भवान् दर्शितवान्। तत्र कथं वदति पुनः यद् धातुग्रहणस्य प्रयोजनं नास्ति? अतः तत्रोच्यते यतोहि आर्धातुक लो निमित्तके लोपे प्रसिद्धेधा न चैष आर्धातुक निमित्तक लोपः। यतोहि लूय् लविता लवितुं लवितव्यम् इत्यत्र यः लोपः वर्तते सः आर्धातुक निमित्तः लोपः नास्ति। अतः आर्धातुक लोप निमित्ताभावात् एतस्य सूत्रस्य प्रवृत्तिरेव भवति निषेधः। अतः तत्र गुणः भवति। लविता लवितुं लवितव्यम् एतानि रूपाणि सिद्ध्यन्ते एव। अतः तदर्थं धातुग्रहणम् आवश्यकं नास्ति इति एकः पक्षः। अपरः पक्षः यः तद् गुणवृद्धिविशेषणम् आर्धातुग्रहणं, तस्मिन् विषये किं चिन्तनमस्ति? तत्र चिन्त्यते अथवा पुनरस्तु गुणवृद्धिविशेषणम्। अत्र उच्यते ननु चोक्तं कुनोपयति इत्यत्र प्राप्नोति। तत्र कथम् अत्र स्यात्? तत्रापि उच्यते नैष दोषः निपातनात् सिद्धं। किं निपातं? चेले क्नोपेः। तो चेले क्नोपेः इत्यत्र क्नोप इति कथनं वर्तते। क्नोप यत् स्वरूपं यद् वर्तते तत्र गुणं विना न भवितुमर्हति। अतः निपाता तत् गुणः क्रियते। यतोहि यलोपार्थं निपातनं तत्र आवश्यकं वर्तते। अन्यथा वर्णमात्राश्रये
अंतरंगे लोपे कार्ये बहिरंगस्य उकः असिद्धत्वात् अत्र यकारस्य लोपः न स्यात्। अतः अत्र निपातनात् तथा करणम् आवश्यकं भवति चिलेन कोपे इत्यत्र। यथा अत्र निपातनात् गुणः भवति तथैव अत्रापि स्यात्। तदर्थम् अत्र गुणवृद्धिविशेषणमपि कर्तुं शक्यते, तत्र न दोषः। एवं रूपेण अत्र विचारः सञ्जातः। अत्रोच्यते परिगणनं कर्तव्यम्। कीदृशं परिगणनं कर्तव्यं? यङ् यक्यवलोपे प्रतिषेधः, अर्थात यत्र यङः लोपः भवति, यकः लोपः भवति, क्य लोपः भवति, वकारस्य लोपः भवति, तत्रैव अयं निषेधः प्रवर्तते, अन्यत्र न प्रवर्तते। यथा बेभिदिता परिवृजा, तो बेभिदिता इत्यत्र परिवृजिता इत्यत्र तत्र यङः लोपः वर्तते। अत्र बेभिदिता अत्र त्रिच् प्रत्ययः, मरिमृजः अत्र किं नाम तत्र क प्रत्ययः। एवमेव कुशुभिता अत्र यक् प्रत्ययः वर्तते। अत्र खण्ड्वादिगणे कुशुभित्यस्य मगधित्यस्य पाठः वर्तते। तो त्रिच् प्रत्ययकृतस्य कुशुभिता इति भवति, लघुल प्रत्ययकृते मगधका इति भवति। अत्रापि यक् प्रत्ययस्य खण्ड्वादिभ्यो यक् इति सूत्रेण भीता या यक् प्रत्ययात् तस्य लोपः जायते। एवं समिधिता दृशदकः इत्यत्र अत्र समिध शब्दात् दृशब् सद्यात् अत्र क्यच् प्रत्ययः भवति, समिध्यति दृशद्यति इति रूपेण तत्र रूपं भवति। अत्र क्य इत्यस्य लोपः भवति। जीवधातोः जीरदानुः इति सूत्रेण अत्र वकारस्य लोपः भवति। तो एतेषु स्थलेषु न धातुलोपः न धातुलोप आर्धातुक इति सूत्रेण गुणवारणाय वृद्धिवारणाय एतत् सूत्रम् आवश्यकम्। अर्थात अयं निषेधः केवलं यङ् विषये, यङ् लोप विषये, यक् लोप विषये, क्य लोप विषये, व लोप विषये प्रवर्तते, अन्यत्र न प्रवर्तते। एवं रूपेण अत्र समाहितम्। प्रश्नः भवति एतत् परिगणनस्य प्रयोजनं किं वर्तते? कथम एतत् परिगणनमस्ति, किं प्रयोजनम्? वार्तिककारः कथयति नुम् लोपे श्रिभ्यनुबन्धलोपे प्रतिषेधात्, नुम् लोपे श्रिभि अनुबन्धलोपे च प्रतिषेधः मा भूत्। अर्थात एतस्य न धातुलोप आर्धातुक इति सूत्रस्य केवलम् एतेषु स्थलेषु एव प्रवृत्ति स्यात् एतस्य निषेध सूत्रस्य, अन्यत्र न भवेत् इत्यर्थः। तेन यत्र नुमः लोपः वर्तते तत्रापि वृद्ध्यादेः प्रतिषेधः न भवतु। यथा नुम् लोपे श्रिभि अनुबन्ध लोपे च प्रतिषेधो मा भूत्। यथा अभाजी भञ्ज धातुः वर्तते, अत्र लुङ् लकारः तिप् प्रत्ययः वर्तते, तत्र चिण् भवति, चिणलुकिने तकारस्य लोपः जायते, चिणः तत्र णित्वात् अत्र अवतुब्धा इति सूत्रेण वृद्धिर्भवति, अभाज इति रूपं जायते। अत्र यतोहि तत्र भञ्ज धातुः अतः नकारस्य लोपः भवति। तो नकारस्य लोपस्य अत्र सत्वात् धातुलोपः वर्तते। चिणि इति आर्धातुः संज्ञकः, तो आर्धातुक लोप निमित्तकस्य अत्र सत्वात् अत्र वृद्धि न स्यात्, न धातुलोपे आर्धातुक सूत्रेण तस्य निषेधः स्यात्। एवं रञ्ज धातुः वर्तते, तस्मात् घय प्रत्ययः रञ्जते इति रागः, अत्र घय प्रत्ययः भवति। तस्मिन् परे अत्र रञ्ज घटकस्य नकारस्य लोपः भवति, अत्रापि धातुलोपः वर्तते। आर्धातुक परे अस्ति एव, तर्हि अत्रापि अदुधा इति सूत्रेण वृद्धिः भवति, तस्य निषेधः स्यात्। एवम् उपवर्हणम् इत्यत्र अत्र वृङ्घ धातुः भवति, अत्रापि नकारस्य लोपः, अत्र ल्युट् प्रत्ययः, तस्मिन् परे अत्रापि नकारस्य लोपः भवति। अत्र गुणकार्यं जायते, तत्र गुणकार्यं न स्यात्। एवम् अत्र श्रीवि धातुः वर्तते,
अत्र शानच् प्रत्यय कृते सति तत्र अश्रेयमाणमिति रूपं जायते। अत्र वकारस्य लोपः वर्तते, अत्रापि गुणस्य निषेधः स्यात्। एवं अनुबन्धलोपविषये वर्तते लूय लविता लवितुम्। एतेषु स्थलेषु स्वतः एव प्रवृत्तिः न भविष्यति यदा परिगणनं क्रियते इति एतस्य तात्पर्यम्। फलतः अत्र परिगणनं करणीयम्। अयं लाभः भवति परिगणन समय विषये। तत्र भाष्यकारः क्षिपति यदि परिगणनं क्रियते स्यदः प्रस्रथः हिमस्रथः इत्यत्रापि न प्राप्नोति। अर्थात स्यन्दुप्रश्रवणे धातुः स्रन्थ धातुः भवति, अत्रापि नकारस्य लोपः। अत्र तत्र अचोण् इति सूत्रेण अत्र तत्र स्यद् इत्यत्र प्रस्रथ इत्यत्र सर्वत्र अतुबधाय इति सूत्रेण अत्र वृद्धि प्राप्नोति। अनेन सूत्रेण तस्य निषेधः भवति। तर्हि अत्रापि निषेधः न स्यात् परिगणने एतेषाम् असत्त्वात्। तर्हि कथम् एतेषां सिद्धिः स्यात्? अत्र तु वृद्धिः स्यात्, तेन स्यादः प्रस्राथः हिमस्राथः एवं रूपेण तत्र स्वरूपम् एतस्य स्यात् प्रयोगस्य इति प्रश्नः। भाष्यकारः अत्र कथयति वक्ष्यत्येतत् निपातनात् स्यदादिषु। अत्र वार्तिककारः एतस्य समाधानं यतो निपातनात् स्यादिषु अग्रे तत्र एतत् वार्तिकं वर्तते, तस्मिन् वार्तिके एतस्य समाधानं तत्र वर्तते। अस्मादेव तदेव वार्तिकं स्मारयति भाष्यकारः। अर्थात् निपातनात् स्यादिषु इति यद् वार्तिकम् अग्रे पठितं वर्तते तत्र एतत् समाधानं वर्तते, तत्र द्रष्टव्यम् इत्यर्थः। अत्र तस्य भिन्नतया विवेचनं न क्रियते। एवं अत्र विचारः सञ्जातः। अधुना प्रश्नः भवति अत्र किं करणीयम्? परिगणनं करणीयं वा न वा करणीयम्? अतएव आक्षिपति भाष्यकारः तत्तर्हि परिगणनं कर्तव्यं। पुनः उत्तरमपि ददाति न कर्तव्यम्। तदा प्रश्नः भवति यत् अभाजी रागः उपवर्हणम् अत्र नुम् लोपेपि अत्र वृद्धिविधानं गुणविधानं वा कथं स्यात्? यतो अत्रापि निषेधः प्रवर्तेत। यदा तत्र परिगणनं क्रियते तदा एतस्य सूत्रस्य निषेधसूत्रस्य प्रवृत्तिः तत्र भवति। तदा उच्यते इक् प्रकरणात् नुम् लोपे वृद्धिः। इग् लक्षणयोः गुणवृद्ध्योः प्रतिषेधः न चैष इग् लक्षणा वृद्धि। अर्थात अभाजी इत्यत्र या वृद्धि, रागः इत्यत्र या वृद्धि, उपवर्हणम् इत्यत्र यः गुणः, सः तत्र इग् लक्षणे गुणवृद्धि नास्तः। इदं सूत्रं यद्वर्तते तद् इग् लक्षणयोः गुणवृद्ध्योः प्रतिषेधं विदधाति। अतुबधाय इत्यत्र अकारस्य वृद्धिर्भवति, उपवर्हणम् इत्यत्रापि तथैव गुणः भवति। एवमत्र एतस्य स्वरूपस्य सत्त्वात् अत्र एतस्य प्रतिषेधस्तत्र प्रवृत्तिरेव न भवति। प्राप्तौ सत्यां निषेधः प्रवृत्तिरेव नास्ति, ततः प्रतिषेधस्य कथा एव नास्ति। एवं रूपेण अत्र समाहितो। तदा कथयति यदि इग् लक्षणयोः गुणवृद्ध्योः प्रतिषेधः स्यदः प्रस्रथः हिमस्रथः इत्यत्रापि न प्राप्नोति। अर्थात् अत्र गुणवृद्ध्योः प्रतिषेधः न भवति। यतोहि अत्र तु स्यदः प्रस्रथः हिमस्रथः इत्यत्र तु इग् लक्षणा गुणवृद्धिः नास्ति। तर्हि कथं प्रतिषेधः? अतुबधाय इति सूत्रेण अत्र तु स्यादेव। इह च प्राप्नोति अबोधः एधः ओद्यः अत्रापि प्राप्स्यति। तदा उच्यते निपातनात् स्यादिषु।
निपातनास्यादिषु प्रतिषेधो भविष्यति न भविष्यति च। अर्थात निपातनास्यादिषु प्रतिषेधः भविष्यति तेन अत्र वृद्ध्यादिकं न भविष्यति इत्यर्थः। एतस्य तात्पर्यः न भविष्यति अर्थात गुणवृद्धि न भविष्यतः, गुणवृद्धिर्न भविष्यति इत्यर्थः। अत्र पुनः उच्यते यद्यपि निपातनास्यादिषु प्रतिषेधः यद् तत्र उक्तवान्, यदा एतेषां तथा तेन रूपेण तत्र निपातनं क्रियते तदा दोषः न भवति इत्यर्थः। पुनः आक्षेपः भवति यदि इगलक्षणो गुणवृद्ध्यो प्रतिषेधः श्रीव्य अनुबंध लोपे कथम आश्रयमाणम् इत्यत्र तत्र गुणः भवति, लुय् लवित इत्यत्रापि गुणः भवति। तदा उच्यते प्रत्याश्रयत्वात् अन्यत्र सिद्धम्। अर्थात आर्धातुक निमित्ते लोपे प्रतिषेधः, आश्रयमाणम् इत्यत्र यः लोपः वर्तते तत्र आर्धातुक निमित्तकः लोपः नास्ति, अतएव एतत् सूत्रस्य प्रवृत्तिः न भवति। तथैव लविता इत्यत्रापि वर्तते, अत्रापि यः लोपः सः आर्धातुक निमित्तकः लोपः नास्ति, अतः अत्रापि न कश्चन दोषः। एवं रूपेण एतस्य समाधानम् अत्र भगवता भाष्यकारेण विहितम्। पुनः आक्षेपः भवति भवता तत्र अभाजिरागौ प्रवणम् आश्रयमाणम् इत्यत्रापि समाधानं विहितम्, किन्तु पूर्वम् आसीत् तत्र जीरदानुः इत्यत्र। अत्र कथं न भवति, अत्रापि वकारस्य लोपः भवति। तो यदि आर्धातुक निमित्त के लोप प्रतिषेधः जीरदानुः अत्रापि न भविष्यति, यतोहि अत्र वर्ण निमित्तः वलोपः न तु प्रत्यय निमित्तः, अत्रापि प्रवृत्तिः न स्यात्। यतोहि प्रत्ययस्य अश्रुतत्वात् अनाक्षिप्तत्वाच्च तत्रोच्यते। वार्तिककारः कथयति रकिज्यः संप्रसारण, अर्थात अयं यः प्रयोगः सः जीव धातोः नास्ति, ये प्राणधारण इति धातु भवति तस्य एतद् रूपमेव नास्ति। तर्हि कस्य रूपं वर्तते? एतद् रूपं ज्या धातु, ज्या वयोहानौ इति धातु भवति। अत्र ज्या वयोहानौ इति धातोः अत्र रक् प्रत्ययः कित्तत्वात् सम्प्रसारणं, यकारस्य सम्प्रसारणं तत्र इ भवति, दीर्घे सति तत्र जीव इति भवति। तेन नैतज्जीवे रूपं रक्केतज्जः सम्प्रसारणम् इति एवं रूपेण समाहितवान्। अतः जीर्दानु इत्यत्रापि न कश्चन दोषः इत्येवं तत्र समाहितवान्। तत्र एकदेशिनः भाष्यं वर्तते, यावता चेदानीं रक् जीवेरपि सिद्धं भवति कथम् उपवरणम्, उपवरणम् इत्यस्य कथं सिद्धिः स्यात्? तदा उच्यते व्रीहि प्रकृत्यन्तरम्। अत्र व्रीहि धातुः वर्तते। पुनः प्रश्नः भवति, यतोहि व्रह व्रीह व्रीहि वृद्धौ इति धातु पाठे पाठः वर्तते, तत्र व्रीह धातोः एतत् रूपं नास्ति, अपितु व्रीहि वृद्धौ धातुः एतत् रूपं वर्तते इति तत्र उच्यते। पुनः प्रश्नः भवति, कथं व्रीहि प्रकृत्यन्तरम् इति? अत्र अर्थात वही इति प्रकृत्यन्तरं, वह व्रीह इति प्रकृतिः नास्ति, व्रीहिः इति प्रकृतिः कथं गृह्यते इति प्रश्नस्य आशयः। तत्रोच्यते अत्र अचि इति हि लोपे उच्यते, अनजादौ अपि दृश्यते निवृह्यते। तो अचि इति हि लोपः भवति, तो अचि परे तस्य लोपः भवति।
सच लोपः अनजादौ अपि दृश्यते। अर्थात अजादि भिन्ने प्रत्यय परे हि पि तत्र हि घटकस्य इकारस्य लोपः भवति, तेन निवृह्यते। अत्र निपूर्वक व्रीहि धातोः अत्र कर्मणि लकारे तो प्रत्यये सार्वधातुको यक् तेन यग तत्र विकरणे सति निवृह्यते इत्यवस्था निवृह्यते इति रूपं जायते। अनिट् इति चोच्यते, इडादौ अपि दृश्यते। इडादौ आर्धातुके परे यत् कार्यं भवति तत्र इडादौ अपि तत् कार्यं दृश्यते। यथा निबर्हिता अत्र गुणः भवति, निबर्हितुम् इत्रापि गुणः भवति। अजादौ अपि न दृश्यते, वृंहयति वृंहकः, वृंहयति यत् अजादि प्रत्ययः तत्र णिच् प्रत्ययः वर्तते, वृंहक इत्यत्र ढौल् प्रत्ययः वर्तते, अत्रापि तथा न दृश्यते। अतः परिगणनस्य आवश्यकता नास्ति, नार्थः परिगणनेन। पुनः तत्र शंका भवति, यदि परिगणनं न क्रियते, भेद्यते छेद्यते, अत्रापि गुणनिषेधस्य आपत्तिः स्यात्। अत्र भिदिर्द्वैधीकरणे छिदिर्द्वैधीकरणे इति धातु वर्तते, अत्र इर् इत्यस्य लोपः वर्तते, तदा उच्यते नैष दोषः, अत्रापि दोषः नास्ति। कथं? धातु लोप इति नैवं विज्ञायते। अत्र धातुं लोपायति इति धातु लोपः एवं रूपेण तस्य रूपं नास्ति। अर्थात् आर्धातुक निमित्तकं यत्र धातु लोपः वर्तते एवं रूपं है, अपितु धातोर्लोपः धातु लोपः इति धातु लोपः। यत्र धातोः लोपः भवति स धातु, धातोर्नाम धात्वंशस्य यत्र लोपः वर्तते स धातु लोपः एवं धातु लोपे। तदा उच्यते अत्र भवान् षष्ठी समासं विदधाति चेत अत्र व्यधिकरण बहुव्रीहि स्यात्, तत्र किं स्यात्? कथं तर्हि धातोर्लोपः यस्मिंस्तदिदं तस्मिन् धातु लोपे इति कथं न स्वीक्रियते? तो यदा अत्र धातोर्लोपः यस्मिन् तदिदं धातु लोपः तस्मिन् धातु लोपे इति इत्थं स्वीक्रियते, तस्य स्वरूपं भवति तत् अदेव उच्यते। अतएव अत्र यः गुणनिषेधः वर्तते, वृद्धिनिषेधः भवति अनेन सूत्रेण, तद् इग्लक्षणस्यैव, यतोहि यत्र इग्लक्षणा वृद्धिः इग्लक्षणः गुणः तत्रैव एतस्य सूत्रस्य प्रवृत्तिः भवति। पुनः तत्र आक्षेपः भवति, यदि तर्हि इग्लक्षणो गुणवृद्धेः प्रतिषेधः पापचकः पापठकः मगधकः दृषदकः अत्र कथं न प्राप्नोति? पापचकः इत्यत्र अत्र पापचकः अत्रापि तत्र वृद्धिः स्यात्, पापठकः इत्यत्रापि स्यात्, मगधकः इत्यत्रापि स्यात्, दृषदकः इत्यत्रापि स्यात्। अत्र कथं निषेधः न प्रवर्तते? तत्रोच्यते पापचकः इत्यत्र यत् यङः लोपः भवति, पापठकः इत्यथैव, मगधकः दृषदकः अत्र यः यक् इत्यस्य लोपः वर्तते, तत्र यङ् घटकः यः अकारः, यक् घटकः यः अकारः, तस्य स्थानिवत् भावः भवति। अल्लोपस्य स्थानिवत्वात् अकार लोपे कृते तस्य स्थानिवत्वात् गुणवृद्धिः न भविष्यतः। तर्हि अव्यवहित पूर्वत्वं तत्र धातुः न भवति, मध्ये अकारस्य व्यवधानात्। अतः अत्र एतस्य न धातुलोप अर्धातुकी इति सूत्रस्य प्रवृत्तिरेव न भवति। एवं रूपेण भाष्यकारः एतस्य सूत्रस्य विषये उक्तवान्। अतः अत्र परिगणनमपि न क्रियते। अथ च एतस्य यत्र तत्र इग्लक्षणा गुणवृद्धेः प्रतिषेध विषयेपि यत् चिन्तनं वर्तते तदपि न भवति। एतत् सर्वं समाहितम्। अधुना वार्तिककारः एतस्य सूत्रस्य प्रत्याख्यान विषये किञ्चित् चिन्तयति। यत् एतस्य सूत्रस्य प्रत्याख्यानं करणीयम्। अनारम्भो वा अनेन
एतद् वार्तिकं भाष्यकारः एतस्य वार्तिकस्य व्याख्यानं विदधाति अनारम्भो वा पुनरस्य योगस्य न्याय्यः। अर्थात अत्र गुणवृद्धि निषेधार्थम एतत् सूत्रम आवश्यकं नास्ति, अतः एतस्य सूत्रस्य उपदेशः नैव करणीयः इति एतस्य आक्षेपस्य आशयः। अनारम्भो वा पुनरस्य योगस्य न्यायः। प्रश्नः भवति चेत् एतस्य नधातुरूप आर्धातुक इति सूत्रस्य तत्र अनारम्भः क्रियते वेभिदितः परिमृजकः इत्यत्र वेभिदिता इत्यत्र गुणस्य या प्राप्तिर्भवति परिमृजकति यदि वृद्धेः प्राप्तिः भवति एवं कुशुभिता कुमिशिधिता समिधिता इत्यत्रापि गुणस्य या प्राप्तिर्भवति तस्य गुणस्य निषेधः कथं स्यात्, वृद्धेः निषेधः कथं स्यात्। अत्रोच्यते अत्रापि अकारलोपे कृते स्थानिवद्भावात् गुणवृद्धि न भविष्यतः। यतोहि अत्रापि यदा यकारस्य लोपः भवति, यदा यङ् इति लोपः भवति, तत्र यकारघटकस्य अकारस्यापि लोपः अस्त्येव। एवं यक् लोपे तत्रापि यकारस्य लोपः, तो सर्वत्र अकारस्य लोपसत्वात् अतः अत्र अचः परस्मिन् पूर्वविधौ इति सूत्रेण स्थानित भाव स्थानिवत् भावसत्वात् अव्यवहित पूर्वस्य प्रकृतेः अलाभात् अत गुणवृद्धि निषेधः न प्रवर्तेत एवं समाहितः। यत्र तर्हि स्थानि भावः नास्ति तदर्थम् अयं योगः वक्तव्यः। अर्थात यत्र स्थानि भावः न भवितुमर्हति तत्र तु एतस्य प्रवृत्तिः गुणस्य प्रवृत्तिः स्यात्, वृद्धेः प्रवृत्तत्व निषेधार्थं न धातु लोप आर्धातुक इति सूत्रम् आवश्यकं भवति। प्रश्नः भवति कुत्र एवं भूतं स्थलं वर्तते यत्र अस्थानि भावः न भवितुमर्हति। यत्र हलचोरादेशः, यत्र हलचोरादेशः अर्थात हल अच अचोः उभयोः स्थाने आदेशः भवति। या लो लुवः पो पुवः मरि मृजा सरीसृपः। अत्र संपूर्णस्य यङ् इति समुदायस्य लोपः भवति। यदा समुदायस्य लोपः भवति तदा तु केवलम् अकारः नास्ति, तर्हि अत्र स्थानिभावोऽपि न स्यात्। यदा स्थानिभावः न स्यात् तर्हि अव्यवहित पूर्वं तत्र लु घटकः उकारः भवति, पु घटकः उकारः भवति, लो लुवः पु पुवः इत्यत्र मरि मृज इत्यत्र ऋकारः तत्र उपधायां भवति, तर्हि सरीसृपः इति तथैव। अतः अत्र गुणवृद्धि निषेधार्थम् एतत् सूत्रम् आवश्यकं भवति। तत्र उच्यते अत्रापि अकारलोपे कृते तस्य तद्भावात् गुणवृद्धि न भविष्यतः। अत्र उच्यते अत्रापि पूर्वं य घटकस्य अकारस्य लोपः अनन्तरम् एक देश विकृत न्यायेन यकारे प्रत्ययत्वमादाय तस्यापि लोपः भवति। तो पूर्वम् अकारस्य लोपस्य सत्वात् अत्र अस्थानिभावः स्यात्। अस्थानिभावस्य सत्वात् अव्यवहित पूर्वत्वस्य लु घटकस्य उकारस्य मरिजिवृत्त्यत्व उभधायाश्च अलाभात् अत्र गुणवृद्धि निषेधस्य प्रवृत्तिर्न भवति। एवं तत्र उच्यते गुणवृद्धि न भविष्यति, लुकि कृते न भविष्यति प्राप्नोति। यदा अत्र समुदायस्य लुक् भवति तदा तु न भविष्यति। तदा भाष्यकारः पुनः पृच्छति अत्र किं करणीयं। पूर्वम् एतदेव निश्चेतव्यम्। पूर्वं लुकेव करणीयम् अल्लोपो वा करणीयं। किमत्र कर्तव्यम्। उच्यते परत्वात् अल्लोपः। तदा उच्यते परत्वात् अल्लोपः क्रियते, किन्तु या लुक् भवति सः लुक् नित्यः वर्तते। कृतेपि अल्लोपे प्राप्नोति अकृतेपि प्राप्नोति। तत्र यत् लुक् भवति यगोच्यते सूत्रेण सः लुक् नित्यं वर्तते। अल्लोपे कृते प्राप्नोति
अल्लोपे अकृते प्राप्नोति तर्हि परत्वात् नित्यं बलवत् भवति। अतः अत्र लुक एव प्रवृत्तिः स्यात् तत्र तथा न भवेत्। अत्रोच्यते लुग अपि अनित्यः, लुग अपि अनित्यः भवति। कथम्? अन्यस्य कृते लोप प्राप्नोति अन्यस्य अकृते। यदा लोपः क्रियते अतो लोपः हि सूत्रेण अकारस्य, तदा य केवल व्यंजन मात्रस्य लुक् भवति। यदा लोपः न क्रियते अज विशिष्टस्य य इति समुदायस्य लोपः प्राप्नोति। अत्र पूर्वं लोपे कृते सति केवलं व्यंजन मात्रावस्था भवति। लोपाभाव पक्षे तत्र हलचो समुदाय स्वरूपं वर्तते। अतः अत्र यह तत्र लुक वर्तते सह शब्दान्तरस्य प्राप्तत्वात् अत्र अनित्यो भवति। शब्दान्तरस्य प्रापण विधिर नित्यो भवति। एवं तत्र समाहितम्। तदा उच्यते अनवकाशस्तर्हि लुक। अत्र लुक अनवकाशः भवति। अनवकाशात् अबाधः स्यात्। तर्हि अतो लोपम् इति अतो लोपः इति सूत्रेण प्राप्तम् अल्लोपम् तत्र अबाधत्वात् बाधित्वा अत्र लुक एव भविष्यति। अतः तत्र गुणवृद्धि निषेधः एतत् सूत्रम् आवश्यकम्। तदा उच्यते सावकाशः लोक। को अवकाशः? अवशिष्टः। अत्र अत्रोच्यते अवशिष्टः अर्थात तत्र अवशिष्टः एतस्य किं तात्पर्यम्? यत् यदा अतो लोपः इति सूत्रेण अकारस्य लोपः भवति तर्हि यः अवशिष्यते यकारः तस्य लोपार्थं तत्र यः लुक् भवति तल्लुक् चरितार्थं भवति। सर्वथा लुक् तत्र निरवकाशः न भवति। अतः अत्र अबाधत्वपक्षः यः वर्तते तस्य सः अत्र हीयते अस्मात् धेतोः परत्वात् अत्र लुक् भवति। एवं रूपेण तत्र अतो लोपे लोपे कृते सत्येव तत्र अकारस्य यकारस्य लोपः यदा अकार लोपः भवति स्थाने गत्वा तत् गुणवृद्धिनिषेधः स्वयमेव स्यात्। तदर्थम् एतत् सूत्रम् आवश्यकं नास्ति इति समाहितम्। पुनरपि अग्रे उच्यते अथापि कथञ्चित् अनवकाशः लुक् स्यात् एमपि न दोषः अल्लोपे योग विभागः करिष्यते अतो लोपः ततः यस्य पूर्वम् अतो लोपः इति भवति ततः यस्य च लोपो भवति इत्येव। किमर्थमिदं? लुकं व्यक्षेत् तद्बाधनार्थं। यत् सर्वस्य लुकं वदेत् तस्य बाधनार्थं। तथा हलः उत्तरस्य यस्य लोपः भवति। एवं रूपेण तत्र एतस्य समाधानं वदति। इहापि तर्हि परत्वात् योग विभागात् लोपो लुकं बाधेत्। कृष्णो नो नाव वृषभो यदीदं नोनुयेति नो नाव अत्रापि तत्र वृद्धि न स्यात्। तदा उच्यते समानाश्रयः लुक् लोपेन बाध्यते। अत्र लुक् लोपः समानाश्रयः। तो समानाश्रयः लुक् लोपेन बाध्यते। कश्च समानाश्रयः? यः प्रत्याश्रयः। अर्थात उभयोः तत्र प्रत्ययम् आश्रित्यैव कार्यं भवति। लोपस्यापि लुकः अपि। अतः अत्र यः प्रत्याश्रयः अत्र च प्रागे प्रत्युत्पत्ति लुक् भवति। अत्र प्रत्युत्पत्तेः प्रागेव लुक् भवति। तस्मात् हेतु अत्र दोषः नास्ति। तत्र पूर्वं यः आक्षेपः आसीत् पृच्छतः हिमस्रथः जीरदानुः निकुचितः अत्र एतस्य किं स्वरूपं स्यात्? तदा उच्यते उक्तं शेषे किमुक्तं निपातनास्यादेषु रकिजा संप्रसारण निकुचिते इति अपि उक्तं। किं सन्निपात लक्षण विधि निमित्तं तद्विघातस्य। अत्र निकुचितम् इति विषये सन्निपात लक्षण विधि रनिमित्त तद्विघातस्य अनेन तत्र समाधानं भवति।
अथ च जीरदानम् इति विषये तत्र यथा रकिजः सम्प्रसारणम् इति कृत्वा इति समाधानमस्ति तेन एतस्य स्वरूपं सिद्ध्यति। एवम् एतस्य सूत्रस्य प्रत्याख्यानं क्रियते। अत्र भूयान् विचारः वर्तते यत् एतस्य सूत्रस्य सम्यक् प्रत्याख्यानं भवति वा न वा भवति, भवति चेत् कथं तत् प्रदर्शितमेव। एवं रीत्या एतस्य प्रत्याख्यानं भवति। एतस्य प्रत्याख्यानं न भवति एतद्विषये यत् चिन्तनं तत् आगामिनि दिने वयं करिष्यामः। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।